हरिः ओम्। ॐ श्री गुरुभ्यो नमः। हरिः ओम्। शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। अथ ध्यानम् पीताम्बरं करविराजित शङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्म तत्त्वम् तत्तावत् भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्तपराभ्याम् अपरकलिनतो निर्मलन्तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वाद्यादच्छादितपरसुख चिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते। निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्तत्त्वकला वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्याम् तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि मत्तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिम विभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकला यावलीकेलिकारम् लावण्यस्यैकसारम् सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निश्चङ्कलीला
निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपरनुकलये मारुतागारनाथ कष्टा ते सृष्टिचेष्टा बहुतर भव खेदावहा जीवभाजा इत्येवं पूर्वमालोचित मजित मया नैव मत्याभिजाने नो चेज्जीवाः कतौ वा मधुरतरमिदं त्वद्वपुश्चित्रसार्द्रम् नेत्रैश्रोत्रैश्च पीत्वा परमरससुधाम्बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरैस्तैरभ्यर्थितान्यभ्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्राङ्गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमर्तिव्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मतत्त्वशेषात् ऐश्वर्यादीशतेने जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्पीतभाग्याः त्वञ्चात्मा राम एवेत्यतुलगुणगणाधार शौर्ये नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजः संहारि वीर्यं विमलमपि यशो निःस्पृहश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलवितसिनः क्वापि ते सङ्गवार्ता तद्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलक प्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रमार्दहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलकौस्तुभम् त्वद्रूपौ वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहा रत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगता शङ्खारिपङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाच्छितलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवातिच्छितम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकम् उष्णाति विष्णो विभो तत्रात्रं मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमयाद चापलबलात् चापल्यवातोदभूत् लक्ष्मीस्तावकरामणीयकभृतैर्व्येयं परेष्वस्तिरेत् यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते
ये त्वध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयिता प्रस्तावदत्तादराम् एवं भूतमनोज्ञतानवसुधा निश्चन्दसन्दोहनम् त्वद्रूपं परचित्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाचयत्यङ्गकम् व्यासिञ्चत्यपि शीतभाष्पविसरैरानन्दमोचोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकृष्टात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामन्नियतस्वधर्मचरणं यत्कर्म योगाभिधम् तद्दूरेत्यफलय्यदौपनिषदज्ञानोऽप्यलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटला ज्ञाचर्य निर्यन्मला बोधे भक्तिपते तवाप्युचितता मायान्ति किन्तावताम् क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनश्चित्तार्द्रत्व मृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी मक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे तत्पतत्प्रेम प्रौढिरसार्द्रता द्रुततरं वातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवा रसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयाम् भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवत्स्वामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशौखप्रशमनदशा नाम कियती न के लोकेऽस्मिन् न निशम्मयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विधदते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्तीश स्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैत प्रसरपरिमग्नाः किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि
सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वत्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतन् दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते प्रभूता दिव्याधिप्रसभचलिते मामकहृदि हृदीयन्त्वद्रूपम् परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः यथा विस्मैर्यासम् दुर्पशमपीडापरिभवान् मरुद्गेहादीश्च त्वयि खलु पराञ्जोऽपि सुखिनः भवत्स्नेही सोऽहं शुभौ परितप्ये च किमिदम् अकीर्तिस्ते माभूत् वरद गदभारं प्रशमयन् भवद्भक्तो तंसं झटिति कुरु माङ्कं सदमन किमुक्तैर्भूयोभिस्तव हि करुणायावदुदीयात् अहं तावत्तेव प्रहितविविधार्थप्रलपितः पुरः तृप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्ति व्यक्तन् नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते इति श्रीमद्भागवत प्रथमस्कन्ध परिच्छेदः समाप्तम्। अथ श्रीमन्नारायणीयं चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिभिर्मयैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत् इन्द्रियाणि विषयादथापहृत्यास्मये भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारयेमधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरात् स्मृताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुत्सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायता सकलमूर्तिमीदृशीं उन्मिषन्मधुरतावृतात्मनाम् सान्द्रमूदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लसत् त्वत्वरात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत्
त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्ष रसिकक्रमेण वा योगवश्यमनिलं षडाश्रये रुन्नयत्यज सुषुम्नयाशनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवर्लक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितोरविपतं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्च्यते ईयते भवदुपाश्रयस्तदा वेद स्वपदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभित्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलत्यो महत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ पंचमं दशकं विराट पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक् प्रक्षये मायायां गुणसाम्यरुद्धविकृतौ वैयागतायालयम् नो मृत्युश्च तदामृतं च समभून् नान्नो नरात्रे स्थितिः तत्रैकस्त्वमशिष्यतः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहाः विश्वं च कार्यौ विभो चिल्लीलारिति मेयुषि त्वयि तदा निर्लीनता माययुः तेषान्नैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत्यभवः एवञ्च द्विपरार्थकालविगता वीक्षांसि सृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय मायत्वयम् मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विविधु तस्याः सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महान्युच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान स्वयं जीवेऽस्मिन् खलु निर्विकल्पमामित्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधता मासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन् नात्येन सत्त्वात्मनाम् देवानिन्द्रियमानिनो कृतदिशा वातार्कपाशाश्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान्
भूयन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातैस्तै च सतो वितशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वत्फलात् शब्दाद्योम ततस्तर्चित विभो स्पर्शन्ततो मारुतम् तस्मादूपमतो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलना दाद्याद्य धर्मान्वितम् भूतग्राम विमन् त्वमेव भगवन् प्राक्षाय प्राकाशयस्तामसात् एते भूतगणास्ततेन्द्रियगणाः देवाश्च जाता पृथक् नोषे कुर्भवनाण्ड निर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्य तानि घटनं हैरण्यमण्डव्यधाः अण्डन्तः खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्बिन्धन्न कृताश्चतुर्दश जगद्रूप विराडाः वयम् साहस्रैकरपादमूर्तिनि वहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षष्ठं दशकं विराट् देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वतन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथोऽसु तलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जघनमम्बरमङ्घनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवा महस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्ध वपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणश्च दशनाश्च मनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुकरन्ध्रमग्निः देवाभुजास्थनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये क्षेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्ज बाहू चारूरुयुग्म चरणं कर्णाम्बुधे ते
संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यः सरित्समुदस्तवश्चरो मां जीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तमं दशकम् हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकार विकसन्नानाशिशिक्षारसः सोऽयौ विश्वविसर्गदत्तहृदय सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयचिन्ताकुलस्वस्तिवान् तावत् त्वं जगतां पतेत पतपे एवं हि वह्यायसीं वाणी मे नमशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दिक्षु द्वीक्षत्किमप्यनीक्षितवता वाक्यार्थमुत्पश्यताम् दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भोपैः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावता दत्विषः नानाभूषणरत्नदीपितदिशो राजाद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नाना दिव्यवधू जनैरभिवृता विद्युल्लता तुल्यया विश्वोत्मानद हृद्यगात्रलतया विद्योदिता शान्तराम् तत्पादाम्बुज सौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदीप्राकृति श्रीवत्साङ्कितमातकौस्तुभमणिच्छायारुणाङ्कारणं विश्वेश्वान्तवरूपमैक्षतविधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संभृत संभ्रमः कमलभू त्वत्पादपातोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानस्य
तस्यैव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्टतन्त्वां भजे आताम्रे चरणे विनम्रतमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयं स्रष्टौ तौ समुदैर् स्रष्टौ तौ समुदैर् यः स भगवन्नुल्लासयोल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते इति श्रीमद्भागवत द्वितीयस्कन्ध परिच्छेदः समाप्तः। अथ श्रीमन्नारायणीयम् अष्टमं दशकम् प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्तत्त्वयेवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनायाम् निद्रात्यसौ त्वयि निलीय समस्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्प जनुषाञ्च परायुषान्तु सुप्तप्रबोधन समास्ति तदापि सृष्टिः पञ्चाशदब्धमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ तन्त्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलील्ये जगन्ति च त्वज्जठरं समीयौः तदेव मे कारणवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः त्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विभुज्य च त्वं जलगर्भशायीन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीयादयिनाभिरन्ध्रात् उदञ्चति किञ्चन दिव्यपद्मम् निलीन निःशेष पदार्थमाला सङ्क्षेपरूपम् मुकुलायमानम् तदेतदम्भोरुह कुड्मलन्ते कलेवरातोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृत संफुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे
त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनम्। स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतः स्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः मगाद्विकसदश्च दृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलम् विलोक तदुपाश्रयन् तव तनुन्नालोकयन् तव तनुन्तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्ययम् कुतः स्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु स्नालरन्ध्राध्वनाम् स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धो लसत्प्रबोध विशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्ट धीर्भुजगभोग भागाश्रयम् किरीटमुकुटोल्लसत्कटकहारकेयूरयं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रखं गलतलोल्लसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदुमापैषिदिश्चादृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिणवर्णित स्वगुणबम्भिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमादधा मुदित चेतसौ वेधसम् शतं कृततपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष किल कंपितं पयसि पंकजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रवृवृते प्रजा निर्मितौ तथाविध कृपाभरो गुरुमरुत्पराधीश्वर त्वमाशु परिपाहि मां गुरदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृज्य
अम्भोजयोनिरससृजित् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानतूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्न वाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोध किल तेन स रुद्रनामा एकादशः व्ययतया च विभिन्नरूपम् रुद्रौ विधाय दयितावनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्गसम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजासृजतपश्चरमङ्गलायेत्याचस्ततं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्तमञ्च वाणिविधाय विधिरङ्गजसङ्कुलोऽभूत् तद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिभानपि सर्वविद्याः कुर्वन्निजानन गणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् आप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् तद्भ्याञ्च मानुषकुलानि विवर्धयंस्त्वम् गोविन्द मारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ एकादशं दशकम् कनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वरः प्रापुरतीतकक्ष्याः भवद्विदृक्षून् भवनविविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ
कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयतौ हरिस्मृतिर्नोऽस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्यां बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भ्यस्त्वतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवस्त्रिभिर्माम् उपेतमित्यात्तकृपन्यगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशुपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषान्यरुन्धान् निजवासनान्धौ तयो हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद्विदधन् गदावान् जलौ जलेशात् सदृशं भवन्तम् निशम्य बभ्राम गवेशयं स्वाम् भक्त्यैकदृश्यः त्वम् निरुन्धि रोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनम् चेति एकादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वादशं दशकम् वराहावतारवर्णनम् भूम्युद्धरणवर्णनम् च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् सृष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमान्यपिपं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं चरणय्यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजं भृथास्त्वम् अप्रे तथा विधिमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरत्कात् सहसूनिभिः स्वैः कोऽसावचिन्त्य महिमा किकीर्तितो मे नासापुटत् किमु भवेदचितस्य मायाम् इत्थविचिन्तय तथा तरिशैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः स्थिताश्च मुनयो नुनुर्भवन्तम् तत्स्तोत्रभर्षुलमनः परिणत्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्तवालधिरवाग्मुखघोरकोणः तूर्णप्रदीर्णजलदः परिपूर्णदक्षिणा
स्तोतॄन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम् भ्रामत्किमिङ्गिलकुलं क्वलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशिताञ्छटिति कूटकिटिर्विभो त्वम् आपातुकानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधा सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्नमुक्ताङ्कुराङ्कित पीवरात्माम् उद्धूत घोरसलिला जलधेरुदञ्चन् क्रीडा वराह वपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतार वर्णनम् भूम्युद्धरण वर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावद्वरद भवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन्दनुजमपि निन्दस्तव बलम् समायावी विष्णुर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमति तेनाभिगतितः नदन् क्वासौ क्वासाविति समन् नदन् क्वासौ क्वासाविति समुनिना दर्शितपतः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विन्ध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुक्तामृतविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोत्कृष्टवियताम् रणालोकत्स्युक्यात् रणलोक्यात्सुक्यान्मिलति सुरसङ्घे द्रुतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्ते तस्मिंस्तव खलु गदायान्दिति भुवः गदाघातात् भूमौ झटिति पतितायामः भोः मृदुस्मेरास्वस्त्यं धनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततः शूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयि छिन्दन्येतत् त्वयि छिन्दत्येनत् करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलो विदुतस्त्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितत घनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहर्तिभिः प्रहर्तिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकायः सोऽयं तव चरणपातप्रमथितः गदद्रक्तो वक्त्राद्तपत दृशिभिः श्लाघितहतिः तदा त्वामुत्तामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छिन्दो रोमस्वपि कुशगणचक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरयिताम्
ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसतः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्यामूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम्। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कर्तमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यम् भगवंस्त्वामयुतं समासिच्छेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसितानवौ विभो त्वं वपुराविष्पुरुषे स्म कर्तमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन् दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्तममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्व्रतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् न पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ता हितकृत्वजननोत्सुकोऽन्यमासीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्त्वमजायथा जनानां पतयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौखात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्येष्वसक्ता त्वमृतकृतवरन्धे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदि पितसाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिकुतगणौघ
प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयम् यदि तु सजति तस्यान् तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः विमलमतुरुपात् विमलमतिरुपातैरासनाद्यैर्मदङ्गम् गरुडसमधिरूढन् दिव्यभूषायुधाङ्कम् रुचितुलिततमालं शीलयेतानुवेलम् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादीः अहः बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशति ग्रहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैन्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च न निपतति काले दक्षिणाध्वोपगामी मयि निहितमकामं कर्म तु दत्पथार्थम् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः इति सुविदितवेद्यां देवहे देवहूतिम् कृतनुतिमनुग्रह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमिप जनहितार्थौ वर्तसे प्रागुतीच्याम् किम परम किमु बहुक्त्या त्वत्पतां भोजभक्तिम् सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वयुपाधत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम पञ्चदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते इति श्रीमद्भागवत तृतीयस्कन्ध परिच्छेदः समाप्तः। अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च दक्षो विरिञ्च तनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे स्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रवर्षुर्नुनुः दैत्यं सहस्रकवचं कवचः स्फरीतं साहस्रवत्सर तपःसमराभिलव्यैः पर्याय निर्मित तपसः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदर्शन्नपि मोक्षधर्मम् त्वं भ्रातृमन्व्रदिकाश्रममध्यवासीः शक्रो तथेशमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम्
कामो वसन्तमलयानिलबन्धुशालीं कान्ताकटाक्षविशिखैर्विकसद्विलासैः विद्युन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगते मृदुहासभाजा भीत्यालमङ्गजवसन्तसुराङ्गनावः मन्मानसन्त्विह जुषध्वमिति ब्रुवाणः त्वविस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलः किल मोहमापुः दत्तान् त्वया च जुगृहस्तपयैव सर्वासि गर्व शमनीं पुनरुर्वशीन्ताम् दृष्टोर्वशीं तव कथाञ्च निशम्य चक्रः पर्याकुलो जनिभवन्महिमामवर्ष मम पर्याकुलो जनिभवन्महिमाममर्षात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव तक्षस्तु धातुरतिनालनयाद्रजोन्दः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्दस भवतनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानीत् क्रुद्धेशमर्दितमुखः स तु क्रुद्धशीर्षः देवप्रसादितहरादथर्लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिश्चरणं गताभूत् अङ्केऽपि तु सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुस्तुतरां सुरुच्या तुस्सन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शंसा आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवातितस्त्वमुदयत् करुणार्द्रचेताः त्वद्रूपचित्रसनिलीनमतेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः
त्वद्दर्शन प्रमद भारतरङ्गितन्तम् दृग्भ्रान्निकम् निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसिदरेण तथा दरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषथा त्वमवगम्य त्वदीयभावम् राजञ्चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुत्याम् शान्त्या प्रसन्नहृदयार्थनदादुपेतात् त्वद्भक्तिमेव सुदृढा मवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन् ध्रुवपते मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वम् वातालयाधिपनिरुन्धि ममामयौखान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतस्तवेन नामा तद्दोषव्यथितमतिस्तराजवर्यः त्वत्पादे निहितमनावनाङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्नौव्रत्य भूचक्रे तव यजनान्ययन्नौरवसीत् सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता तथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोऽपि दिष्टैः सूताद्यः परिणुत भावि भूरि वीर्यः वेनार्त्य कबलित सम्पदन् धरित्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानं यजति मुखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुश्शतमखं येत्यनीचवेषः हृत्वाश्वन्तवतनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषम् रुन्धाने कमलभवे कृतोत्समाप्तौ साक्षात् त्वं मधुरपुमक्षथा स्वयं स्वम्
तत्तत्तौ वरमुपलभ्य भक्तिमेकाम् गङ्गा ते विहितपदः कदापि देव सत्रस्तं विहितपदः कदापि देव गङ्गा तत्तत्तौ वरमुपलभ्य भक्तिमेकाम् गङ्गा ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्लिष्ठाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं तदा दधानः स्वात्मानं स्वयमगमो मनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौखं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीय पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम् कृतोस्तु नप्ता कृतुधर्मकर्मटः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसस्तु तान् अजीचनत्वत् करुणाङ्कुरानिव पितुः सिसृक्षा निरतः शासनात् पितुः श्रीसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्दृशुर्मनोहरम् तदा भवत्तीर्थमितं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्तवस्तवम् तुवञ्जपन्तस्तव तुवञ्जपन्तस्तममीचलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वाद प्रसादमीश्वियान् बभूव कालो ध्रुवन्न शीघ्रता तपोभिरेव मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारत प्रतर्षितात्मा भवदात्मताय्ययौ कृपाबलानैव पुरः प्रचेतसां प्रकाशमागाः पतकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसान्तावदयाचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान्तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तत्क्षणाच्च मां पयास्यथेति न्यगतो मुदैवतान् ततश्च ते भूतलरोतिनस्तरून् हृदा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान्तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धियाम् अवापुरानन्दपदं तथाविधः त्वमीशवातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते इति श्रीमद्भागवत चतुर्थस्कन्ध परिच्छेदः समाप्तः। अत श्रीमन्ना
अथ श्रीमन्नारायणीयम् 20तमं दशकम् ऋषभयोगीश्वरचरितवर्णनम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्निध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुश्चै कृतयज्ञकर्मा अभीष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्घ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदता बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूर्वृषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविताशेष जनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पतन्ते इन्द्रस्ततद्वच् तत् इन्द्रस्त्वदुत्कर्ष कृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा त्वदा त्वन्निजयोगशक्त्या स्ववर्षमेनाद्यव्यधदासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अतोद्वहन्नात्मरताशयोऽपि अजीनन् तत्र शतन्तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा भवानभावन्योगि भवा न वा भवन्योगि वरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैकाश्वतीतिस्तव शेषपुत्राः तपोबलाद्भूसुरभूयमीयुः उक्त्वा सुतोऽभ्यतमुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नाम् महीमहीनात्मरसाभिलीनः शयुव्रतङ्गो मृगकाकचर्याम् चरन्नाप्यपरं स्वरूपम् दवावृताङ्गः कुटकाचले त्वम् तापान् ममापा कुरुवात नाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम 20तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन् नमस्ते। नारायणाखिलगुरो भगवन् नमस्ते। अथ 21तमं दशकम् जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम्। मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे ऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवः यशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन् नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनिकेतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजयापतिस्तुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकाम तनुं भजे त्वाम्
रम्येषु दीचि खलु रम्यकनाम्नि वर्षे त्वद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमौतराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु पुरुषु प्रियया संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राङ्घ्रघृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् नारायणो नरसखः परिपाहि भूमन् लाक्षेकरूपमयिशाल्मल इन्दुरूपम् द्वीपे भजन्ति कुशनामनिवह्निरूपम् क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धि नरकं मम सिन्धुशानीम् पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम् एकविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते इति श्रीमद्भागवत पञ्चमस्कन्ध परिच्छेदः समाप्तः। अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलाम् स्वतः प्रशान्तोऽपि तथा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तथौ भवन्नाम युते सुते रतिम् समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीनभिलक्षणप्रिया समृत्युकाले यमराजकिङ्करान्
समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीनभिलक्षणद्भिया पुरामनात्वत्स्मृतिवासनाबलात् जुहावनारायणनामकं सुतम् दुराशयस्यापि तथात्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोऽभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चते त्यारुरुधुर्बलादमीम् निवारितास्ते निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्या विहिता वृतादयः पुनन्ति पापान् न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति त्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहिन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणां बुद्ध्यापि मुकुन्दकीर्तनं दहत्य गौखान् महिमा स तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इतीरितैर्याम्य भटैरपाश्रिते भवद्भटानां च गणेति रोहिते भवत्स्मृति कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदैव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनव्यधितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं ददिथ ताञ्च वधूमसिक्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापम् भक्तोत्तमस्पर्शिरनुग्रहमेव मेने षष्ट्या ततो दुहितृतः कुलौघान् दौहित्रसूनुरततस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयतीन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रहीन्द्रपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैर्मुह्यदवश्यस्तव माययासौ तन्नारदस्तु सममङ्गिरसाम तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपितन्ययुक्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन्
विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजत् भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोददाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निश्शङ्कमङ्गकृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमः सत्त्वमयाचितशापमोक्षः वृत्रासुरा त्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममाभास्य गतः पतन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे तुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवना पवनालयेश तत्तादृशत्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते इति श्रीमद्भागवत षष्ठस्कन्ध परिच्छेदः समाप्तः।